वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां पती नतोऽस्म्यहं त्वाखिलहेतुहेतुं नारायणं पूरुषमध्यमव्ययम् यन्नाभिजातादरविन्दकोशात् ब्रह्माभिरासीत् यत एष लोकः। इदानीं महत् सौभाग्यस्थानं श्रीमद्भागवत सप्ताहविधिना पारायणादिकं तेन रूपेण भगवतः श्रीकृष्णस्य आराधनं च भगवतः दिव्य अनुग्रहेण सम्यक् सम्पूर्णतां प्राप्तम् इति परमपूज्यानां महागुरूणां प्रत्यक्षदैवभूतानां समनुग्रहेण अन्येषां च भागवत आचार्याणाम् अनुग्रहेणैव अस्माकं जन्मनि ईदृशं भाग्यं फलति। नो चेत् भागवत श्रवणं वा भागवत पारायणं वा न सुलभतया सर्वेषां लभ्यते, अपि तु भाग्यविशेषवतामेव लभ्यते। तत्रापि मूलहेतुः परिपूर्ण अनुग्रहः गुरूणाम् इति तत्र संशयः नास्ति। गुरोरनुग्रहेणैव पुमान् पूर्णः प्रशान्तये इति तावत् भगवतः कृष्णस्य वचनम् अस्ति किल। तद्वत् भागवतपारायणेन कथाश्रवणेन च किं लभ्यते, किं फलम्? अनेकानि पुराणानि सन्ति, 18 पुराणानि सन्ति, उपपुराणानि अपि अनेकानि सन्ति, इतिहासद्वयमस्ति। भारतदेशे अनेकग्रन्थाः सन्ति वेद अनुसारिणः। वेदः एव मूलभूतः ग्रन्थः। वेद अनुसारिणः अनेके ग्रन्थाः सन्ति, तथापि सर्वेषु तेषु भागवतम् अत्युन्नतम् अतिश्रेष्ठं पुराणानाम् इदं तथा इति कथयन्ति। निम्नगानां यथा गङ्गा, देवानाम् अच्युतो यथा, वैष्णवानां यथा शम्भुः, पुराणानाम् इदं तथा। नदीषु गङ्गा श्रेष्ठा, देवेषु अच्युतः श्रेष्ठः, वैष्णवेषु शिवः श्रेष्ठः। तद्वत् पुराणेषु भागवतम् अतिश्रेष्ठम् इति श्लोकः भागवते एव अस्ति। श्रीमद्भागवते एव अयं श्लोकः अस्ति। किं श्रेष्ठ्यं, कुतः उत्तमः इति कथ्यते इति शङ्का। तत्र समाधानमपि श्रीमद्भागवतमेव कथयति। तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारणपरो भक्त्या विमुच्येन्नरः इति अस्ति। श्रीमद्भागवतपुराणे ज्ञान भक्ति वैराग्ययुक्तं नैष्कर्म्यमस्ति इति। सामान्यतः पुराणपठनात् ज्ञानं लभ्येत अथवा क्वचित् भक्तिः लभ्येत, परन्तु भागवते तु एकैकस्मात् अपि श्लोकात् ज्ञानं भक्तिः वैराग्यम् इति सर्वं लभ्यते इति। ज्ञानभक्तिवैराग्यपूर्णं पुराणम् इदम् इति वक्तुं शक्यते। सामान्यतः एवं कथयन्ति, श्रीमद्रामायणेन ज्ञानं लभ्यते, तत्त्वज्ञानं लभ्यते, महाभारतेन वैराग्यं लभ्यते। कुतः इति चेत् तत्र भ्रातॄणामेव परस्परं कलहः, कुटुम्बे अन्तःकुटुम्बे कलहः इति तद्दर्शने वैराग्यं लभ्येत। परन्तु श्रीमद्भागवते ज्ञानं भक्तिः वैराग्यं नैष्कर्म्यम् इति सर्वम् अत्र भगवतः अनुग्रहेण लभ्यते इति वदन्ति।
अनुभवपूर्वं वदन्ति, न केवलम् उक्तिः। यथा उदाहरणम् एकं वदामि। श्रीमद्भागवते प्रसिद्ध ऐतिहासिकी कथा गजेन्द्रमोक्षकथा। सर्वे वयं जानीमः। ग्राहेण गृहीतः गजेन्द्रः न केवलं श्रीमद्भागवते, वामनपुराणे, बहुत्रपुराणेषु प्रसिद्धा इयं कथा। तत्र वामनपुराणे उक्तमस्ति, बालानां शिशूनां का कथा प्रथमं वक्तव्या। शिशूनां कृते कथा वक्तव्या। शिशूनां कृते कथां कथयन्ति पितामहः मातामहः पितामह्यः कथयन्ति। का कथा प्रथमं वक्तव्या इति प्रश्नः। तत्र उच्यते प्रह्लादकथा प्रथमं वक्तव्या इति। अतः सः अपि शिशुप्रायः बालप्रायः इति। तदुपरि वामनपुराणे एकः प्रश्नः, सत्यं, परन्तु प्रह्लादस्य निकटे का कथा प्रथमम् उक्ता इति। प्रह्लादस्य माता कयाधुः इति। प्रह्लादस्य पिता तावत् हिरण्यकशिपुः, तस्य कथा अन्या। प्रह्लादस्य माता कयाधुः इति प्रसिद्धा। वेदे अपि प्रह्लादो हवैकायाधवः इति अस्ति। प्रह्लादः कायाधवः इत्येव प्रसिद्धः। कयाधुसुतः, कयाधुसुतवायसद्भरतपुङ्गवत् द्रौपदी विभीषणभुजङ्गम व्रजगणां वरीषादयः भवत्पदसमाश्रिताः भयविमुक्तिमापुर्यथ लभेम हि तथा वयम् इत्यादि श्लोकमस्ति। कयाधुसुतः इति प्रह्लादस्य नाम। मात्रा प्रसिद्धिः पुत्रस्य। प्रह्लादुः न हिरण्यकशिपोः पुत्रः, अपि तु कयाधोः पुत्रः इत्युक्ते कयाधोः गुणाः एव प्रह्लादे सन्ति, तत् हिरण्यकशिपोः गुणाः इत्यर्थः। प्रह्लादस्य निकटे मात्रा कयाध्वा का कथा वर्ता इति चेत् तत्र गजेन्द्रमोक्षकथा एव उक्ता इति तु वामनपुराणे सूचितमस्ति। तत्र ग्राहेण गृहीतः गजेन्द्रः आदिकारणभूतं श्रीमन्नारायणम् आह्वयामास। आदिमूलम् इति अखिलहेतुः कारणभूतः निष्कारणाय समस्तकारणाय इत्यादिकमस्ति किल श्रीमद्भागवते एव। तादृश आदिकारणभूतः आहूतः। तदानीं सर्वे देवाः तत्र सन्नद्धाः। कः तत्र अहं नाहम् इति ते कथयन्ति। अहं न आदिकारणभूतः, अहं न आदिकारणभूतः, आदिमूलकारणभूतः अहं न इति सर्वे देवाः कथयन्ति। किन्तु साक्षात् भगवान् श्रीमन्नारायणः गरुडारूढः तत्र आविरासीत्। गजेन्द्रस्य दुःखं निवारयामास। ग्राहञ्च हतवान् चक्रप्रयोगेन इत्यादिकमस्ति किल। तत्र इदं परमतत्त्वं जगतः प्रपञ्चस्य आदिकारणभूतः परमात्मा श्रीमन्नारायणः भगवान् इति। इदं तत्त्वं बालानां मनसि इदानीं सम्यक् उद्यते। अनेकश्रुतिपठनेन, अनेकवेदवाक्यविचारणेन, अनेकपुराणवाक्यविचारणेन यः अर्थः निर्णेतव्यः सः अनया कथया सुलभया रीत्या बालानां मनसि इदानीं प्रक्षिप्तः इति ज्ञानम्। आदिमूलभूतः नारायणः। वेदविचारः, इतिहासपुराणविचारः पश्चात् भवतु। इदानीं बालाः इदानीम् अवगच्छन्ति आदिकारणभूतः। तत्र ज्ञान एवं ज्ञानं, ज्ञानविरागभक्ति एवं भक्तिः अपि अस्ति। पश्चात् आलोचने नारायणः झटिति तत्र आगतवान्। यथा अनेके महर्षयः तपांसि चरन्ति, तेषामपि अप्रत्यक्षभूतः नारायणः गजेन्द्रस्य आह्वाने झटिति तत्र आगतः। किमर्थम् आगतः इति चेत् भक्त्या। गजेन्द्रस्य तादृशी भक्तिः वैराग्यमपि। अयं गजेन्द्रः गजसमूहस्य राजा भवति। यदा ग्राहेण गृहीतः अयं, तदा इतरे गजाः सर्वे केवलं त्यक्त्वा गतवन्तः, परित्यज्य गतवन्तः इतरे गजाः। कृष्णप्रेमीस्वामिनः अनुभवम् एवं वदन्ति, सर्वे तत्र मिलित्वा अस्माकम् अपरः नेता, अपरः नायकः आवश्यकः
इति कृत्वा अपरं नायकमपि तत्र ते सम्पादितवन्तः। अतः वैराग्यम् इदानीं गजानाम् उपरि विश्वासः गजस्यापि नास्ति, आत्मनेपि विश्वासः नास्ति। अहङ्कारः ममकारः इति सर्वाः यदा परित्यक्तः तदा भगवान् श्रीमन्नारायणः तस्य एकागतिः नारायणपरागतिः इति नारायणः परागतिः भवति इति तावत् सकलसुहृद्बन्धुजन विजितस्य गजेन्द्रस्य यथा नारायणः एव परागतिः इति बुद्धिः उत्पन्ना तद्वत् तादृशं वैराग्यम् अस्ति चेदेव इदं तत्त्वमपि सुप्रतिष्ठितं भवति इति वैराग्यमपि तत्र सूच्यते। एवं भागवते श्रीमद्भागवते एकैकस्यामपि कथायां ज्ञान भक्ति वैराग्यं ज्ञानभक्ति वैराग्यानि पूष्यन्ते। आद्यं तावत् एतानि उत्पाद्यन्ते, अनन्तरं पुनः पुनः श्रवणेन एतानि पोष्यन्ते। यथा सेल् फोन् चार्ज् कुर्मः तद्वत् चार्ज् गतं चेत् पुनः एकवारं भागवतपारायणं पुनः भागवतकथाश्रवणेन पुनः पुनः तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् अपरञ्च नैष्कर्म्यम् आविष्कृतम्। नैष्कर्म्यं नाम फलाभिसन्धियुक्ते कर्मणि वैराग्यम्। न कर्मणाम् अनारम्भात् इति भगवद्गीतायाम् अस्ति किल, न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव। नैष्कर्म्यं नाम किमपि कर्म अकृत्वा तूष्णीं भवः इति नास्ति। न कर्मणाम् अनारम्भात् नैष्कर्म्यं, किन्तु कर्मणि क्रियमाणे अपि इदं भगवतः कर्म, भगवानेव स्वस्मै स्वप्रीत्यै स्वयमेव कारयति इति अनुसन्धानम्। एवञ्च तादृश नैष्कर्म्यं कर्म कुर्वाणः अपि एवम् अनुसन्धते इति। नैष्कर्म्यं केवलं नैष्कर्म्यं न फलप्रदं, नैष्कर्म्यमपि अच्युतभाववर्जितं न शोभते ज्ञानमयं व्यर्थम् इति श्रीमद्भागवते उच्यते किल। अच्युतभाववर्जितं नैष्कर्म्यं तावत् तादृशवैराग्येन फलं किमपि नास्ति, शुष्कवैराग्यं भवति। यत् वैराग्यं भोगयुक्तं वैराग्यम् एकमस्ति, कृष्णभक्तियुक्तं वैराग्यम् एकमस्ति। तादृशं वैराग्यं भागवतेन इदानीं संवर्ध्यते इति कथयन्ति। एतादृशं श्रीमद्भागवतं तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं। तत् शृण्वन् विपठन् विचारणपरः भक्त्या विमुच्ये नरः। तादृशं भागवतं शृण्वन् विपठन् पुनः पुनः विशेषेण पठन् विचारणपरः पुनः तत्र विचारणमपि कर्तव्यम् इति अत्र उच्यते। अथातो ब्रह्मजिज्ञासा इति अस्ति किल, तद्वत् अथातो भागवतजिज्ञासा इत्यारभ्य भागवतविचारः अपि कर्तव्यः। नैके विचारविषयाः सन्ति इति सूचयितुमेव जन्माद्यस्य यतः इति आरभ्यते। यदा वेदान्तशास्त्रे जन्माद्यस्य यतः इति प्रथमं सूत्रम्, अत्रापि जन्माद्यस्य यतः इति प्रथमं वाक्यमस्ति। जन्माद्यस्य यतोन्मयात् स्वराट् इत्युक्ते नित्यम्। भागवतविचारः अपि आवश्यकः। विचारः नाम न वाक्कलहः, मनसि विचारः। श्रवणं मननम् इतिवत् मनसि विचारः। एवञ्च श्रवणं पठनं विचारणं तत् शृण्वन् विपठन् विचारणपरः भक्त्या एवं प्रेमाणे भक्त्या विमुच्येत तर्हि मोक्षः मोचनं भवति। मोचनं केन कारणेन भवति? श्रवणेन वा पठनेन वा विचारणेन वा। एतत् त्रयेनास्ति भक्त्या विमुच्येत नरः। श्रवणं पठनं विचारणम् इति त्रयमपि यदि भक्तियुक्तं भवति तर्हि तत्र भक्तिः इत्येकः अंशः प्रधानभूतः अंशः अवतिष्ठते इति कृत्वा भक्तिकारणात् पुरुषः मोक्षं प्राप्नोति इति। एवञ्च भक्तिविशिष्टतया श्रवणमन्नं भागवतमाहात्म्ये अपि तत्र उच्यते किल। भक्त्या श्रुतवान् कश्चन सद्यः मोक्षं गतवान्, भागवतप्रवचनं यः कृतवान् तस्य मोक्षः न प्राप्तः, भागवतश्रवणं यः कृतवान् तस्य मोक्षः प्राप्तः इत्यस्ति किल। तद्वत् भक्त्या विमुच्ये नरः इति गच्छते। एवञ्च सर्वेषु पुराणेषु सत्सु श्रीमद्भागवतम् अत्युन्नतम् अतिश्रेष्ठम् इति कृत्वा सर्वेषु सम्प्रदायेषु शिष्यभागवतपारायणार्थं तत्र अनुष्ठीयते। अद्वैतसम्प्रदाये, द्वैतसम्प्रदाये, विशिष्टाद्वैतसम्प्रदाये, औत्तरीयाणां सम्प्रदाये सर्वत्र च भागवतस्य यादृशं माहात्म्यमस्ति तादृशम् इतरपुराणानां नास्त्येव।
प्रचारः प्रसारः च अस्ति। इतरपुराणानां नामानि अपि अस्माभिः सम्यक्तया वक्तुं न शक्यन्ते। तादृशं शैत्यं महर्षिभिरपि दत्तं, सम्प्रदायेपि आगतम्। एतादृशस्य पुराणस्य प्रवचनेन नूनं भगवान् तृप्तः सन् सर्वेषां सकलसम्पत् समृद्धिप्रदः भवति। विशिष्य ज्ञानभक्तिवैराग्यप्रदः भवति। विशिष्य च क्षेत्रमाहात्म्यम्। अस्मिन् क्षेत्रे गतोऽस्म्यहमिति श्लोकः उक्तः किल, अपूर्वस्य श्लोकः, अपूर्वस्तुतो श्लोकः। गतोऽस्म्यहं त्वाखिलहेतुहेतुं नारायणं पूरुषमाद्यमौल्यं यन्नाभिजातात् अरविन्दकोशात् ब्रह्माविरासीत् यत एष लोकः। यन्नाभिजातात् अरविन्दकोशात् ब्रह्मा आविरासीत् इति पद्मनाभस्तुतिः तत्र क्रियते। श्रीकृष्णस्तुतिव्याजेन अपूर्वः तत्र गङ्गायां निमग्नः, अन्तर्गङ्गा, गङ्गाजलस्य अन्तः पद्मनाभं पश्यति, पुनः बहिः श्रीकृष्णं पश्यति इत्यस्ति किल। अतः एवं स्तौति, एवम् अपूर्वस्तुतौ अस्ति। साक्षात् श्रीकृष्णस्य अवतारः श्रीपद्मनाभः इति तावत् क्षेत्रमाहात्म्ये अस्ति। ब्रह्माण्डपुराणे क्षेत्रमाहात्म्ये दिवाकरयतेः प्रत्यक्षार्थं साक्षात् श्रीकृष्णः एव अत्र आविर्बभूव इति। श्रीकृष्णस्य एका न्यूनता कृष्णावतारे आसीत्। का इति चेत् कृष्णावतारलीला सर्वापि लीला उत्तरदेशे एव प्रसिद्धा, दक्षिणदेशे नास्ति। श्रीरामावतारस्य दक्षिणदेशपर्यन्तम् आगतवान्। अत्र सेतुनिर्माणपर्यन्तं श्रीरामावतारस्य माहात्म्यमस्ति। श्रीरामसेतुः इत्यस्ति किल। एवं च दक्षिणदिक्पर्यन्तं तत्र बहवः देशाः श्रीरामपादेन पाविताः भूताः सन्ति। परन्तु कृष्णावतारस्य माहात्म्यं तत्रैव स्थगितं वर्तते, उत्तरदेशे एव, दक्षिणदेशे नास्ति किल इति शङ्कायां तदर्थमेव कानिचन वृत्तान्तानि आगतानि। यथा गुरुवायूरुक्षेत्रे आविर्भावः, गुरुणा वायुना सह यथा वा उडुपिक्षेत्रे भगवतः सन्निधानम् इत्यस्ति किल। तद्वत् अस्मिन् क्षेत्रे अपि दिवाकरयतेः तत्र प्रत्यक्षार्थं भगवान् श्रीकृष्णः द्वारकातः एतावद्देशपर्यन्तम् अनन्तकाले इति प्रसिद्ध एतावद्देशपर्यन्तम् आगतवान्। दिवाकरयते इति आगतवान्। तत्र श्रीकृष्णः अपूर्वस्य यथा प्रदर्शनं दत्तवान्, तद्वत् दिवाकरयतेः श्रीपद्मनाभरूपेण दत्तवान् इति तावत् अत्र पुराणकथा अस्ति, क्षेत्रमाहात्म्यकथा अस्ति। एवञ्च उडुपि गुरुवायूर् तुल्यं क्षेत्रम् एतदपि भवति इति कृत्वा भवतः सर्वे कृष्णसेवानिरताः, सर्वे कृष्णभक्ताः इति अस्माकं सर्वेषाम् अनुग्रहार्थं श्रीपद्मनाभः एतादृशं संकल्पितवान् इति मन्ये। पुनः सर्वेभ्यः भागवतेभ्यः मम नैमिषान् प्रणामान् समर्प्य विरमामि। गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे प्रणीमहे च तत्राद्यो दम्पती जगतापति। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ಸಿಂಪಲ್ ಆಗಿತ್ತು ನಮಗೆ. ಬಹಳ ಭಾಗವತ ನಿಷ್ಣಾತರು ಆಚಾರ್ಯ ತೀರ್ಥಾಚಾರ್ಯರು. ಅವರಿಗೆ ಬಹಳ ನಮಗೆ ದರ್ಶನಾದಿಗಳ ವ್ಯವಸ್ಥೆ ನಿತ್ಯ ಕರ್ಕೊಂಡು ಅವರಿಗೆ ದೇವರ ದರ್ಶನಾದಿಗಳೆಲ್ಲ ಮಾಡಿಸಿ ಇವೆಲ್ಲ ವೇದಪಾರಾಯಣದ ವಿದ್ವಾಂಸರು ಎಲ್ಲರೂ ಕೂಡ ಅಕ್ಷರವಾಗಿ ಬಂದಿದ್ದಾರೆ. ಎಲ್ಲರಿಗೂ ಸೌಭಾಗ್ಯ ವೇದಗಳಿಗೆ ಬಂದಿದ್ದೆಲ್ಲ ಒಂದು ಉತ್ಸವ ಕೂಡ ತಪ್ಪದೆ ಪ್ರತಿನಿತ್ಯವೂ ಉತ್ಸವದ ದಿನದಲ್ಲಿ ಬಂದು ನಿಂತು ಪಾರಾಯಣ ಮಾಡ್ತಾರೆ. ಯಾರೂ ಕೂಡ ದಕ್ಷಿಣೆಯನ್ನು ಅಪೇಕ್ಷಿಸಿಕೊಂಡು ಬರೋಂಗಿಲ್ಲ. ಇವರು ಈಗಿನ ಕಾಲದಲ್ಲಿ ವೇದವನ್ನು ಕಲ್ತ್ರೆ ಕೂತು ಒಂದು ಕಡೆ ವೇದ ಪಾರಾಯಣ ಮಾಡಿದ್ರೇನೆ 2,000 ರೂಪಾಯಿ 3,000 ರೂಪಾಯಿ ಬಂದ್ಬಿಡುತ್ತದೆ. ಅಂತ ಜಾಗದಲ್ಲಿ ಕಂಠಸ್ಥವಾಗಿ ಎಲ್ಲಾ ವೇದವನ್ನು ಇಟ್ಟುಕೊಂಡು ನಾವು ಸಮುದ್ರ ಸ್ಥಾನಕ್ಕೆ ಹೋಗಿದ್ವಿ. 9 ಕಿಲೋಮೀಟರ್ ಇಲ್ಲಿಲ್ಲ. ಈ ಒಳಗಡೆ 4 ಪ್ರದಕ್ಷಿಣೆ
4 ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಹೋಗ್ಬೇಕು. ಇವರೆಲ್ಲರೂ ಅನುಭವಿ ಎಲ್ಲರೂ ಸ್ವತಃ ವೇದ ಹೇಳ್ಕೊಂಡು ನಡಿಬೇಕಾದ್ರೆ ಕಾಲು ಮಾಡುತ್ತೆ, ನಡಿಬೇಕಾದ್ರೆ ಉಪವಾಸ ಬರುತ್ತೆ, ಏನಿಸಿ ಬರುತ್ತೆ, ಸಾಕಾಗುತ್ತೆ, ಹಾಕುತ್ತೆ, ಹೋಗುತ್ತೆ. ನಾನೆಲ್ಲ ಕಡೆ ಒಂದೇ ಪ್ರಕಾರವಾಗಿ ವೇದವನ್ನು ಉಚ್ಚಾರ ಮಾಡ್ತಾ ಸ್ವತಃ ಅಲ್ಲಿ ಸಮುದ್ರ ಸ್ನಾನ ಮುಗಿಸ್ಕೊಳ್ಳೋ ತನಕ ಸತತವಾಗಿ 9 ಕಿಲೋಮೀಟರ್ ನಡ್ಕೋತ ಪ್ರಯಾಣ ಮಾಡೋದು ತುಂಬ ಕಷ್ಟ ಇದೆ. ಹರಟೆ ಹೊಡ್ಕೊಂಡು ಮಾಡ್ಬೋದು, ಹರಟೆ ಹೊಡಿತಾ ಎಂಜಾಯ್ ಮಾಡ್ತಾ ಏನೋ ಜೋಕ್ ಹಾಕೋತ ಮಾಡ್ಬೋದು. ವೇದ ಪಾರಾಯಣ ಮಾಡ್ತಾ ಭಕ್ತಿಯಿಂದ ಹೋಗೋದು ತುಂಬ ಕಷ್ಟ. ಯಾಕಂದ್ರೆ ನೀವು ಗೀತಾ ಪಾರಾಯಣ ಮಾಡ್ಕೋತ ವಾಕಿಂಗ್ ಮಾಡಿ ಅವಾಗ ಅದಕ್ಕೆ ಕಷ್ಟ ಗೊತ್ತಾಗುತ್ತೆ. ಹಾಗೆ ಈ ಬಿಸಿಲಲ್ಲಿ, ಈ ಬಿಸಿಲೊಳಗಡೆ ತಲೆ ಮೇಲಿನಿಂದ ಕಾಲ ಮೇಲಿನಿಂದ ಬಾಯಲ್ಲಿ ವೇದ ಹೇಳ್ಕೋತ ಪಾರಾಯಣ ಮಾಡಿ ದೇವರಲ್ಲಿ ಭಕ್ತಿ ನಿಮಗೆ ಹೇಳ್ದಂಗೆ ಇಲ್ಲಿ ಏನೋ ಅಪೇಕ್ಷೆ ಇರುತ್ತೆ. ದೇವರ ಭಕ್ತಿಯಿಂದ ಅದನ್ನು ಪಾಲನೆ ಮಾಡ್ತಾರೆ ಬಂದಿದ್ದಾರೆ. ನಮ್ಮ ಭಕ್ತಿಯ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರ ಅನುಗ್ರಹ ಹೀಗಾಗಿ ನಾನು ಅವರಿಗೆ ಶ್ರೀಕೃಷ್ಣ ಅರ್ಪಣಮಸ್ತು. ನಾಹಂ ಕರ್ತ ಹರಿಕರ್ತ ಪೂಜಾ ಧನಜಾತಿಲಂ ಪ್ರಸಾದ ಪುನಃ ಪುನಃ ಕರ್ಮನ್ಯಾಸೋ ಹರಾಯ ವಿಷ್ಣು ತೃಪ್ತಿಕರಸ್ಸದ ಅನೇನ ಭಾವೇನ ವಾಪ್ನವತು ನಮಃ ಶ್ರೀಕೃಷ್ಣ ಅರ್ಪಣಮಸ್ತು. ಶ್ರೀ ಅನಂತಾರ್ಪಣಮಸ್ತು.